व्याख्यामुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन् माम् आविर्भूयादनघमहिमा मानसे वागधीशः। श्रीगुरुभ्यो नमः। वंदे संस्कृतमातरम्। सर्वेभ्यः शुभसायं नमस्काराश्च। चतुर्थाङ्कस्य अन्तिमघट्टे स्मः। इदानीम् अत्र उदयनः वासवदत्तां स्मृत्वा रोदिति तस्य मनः व्याकुलम् अस्ति। सः वदति रोदनात् किञ्चित् दुःखं लघु भवति इति। तत्र अश्रुपात प्राप्तान्रण्यां याति बुद्धिः प्रसादम्। आन्रण्यम् इत्युक्ते ऋणविमोचनम्। अश्रुपातेन यद् विरहावस्था अस्ति तेन दुःखं यद् भवति तेन तद् ऋणविमोचनं भवति इति सः वदति। विदूषकः तस्य मुखम् अश्रुपातेन क्लिन्नम् इत्युक्ते आर्द्रम्, इट् इस् वेट् वित् टियर्स्। तत्र भवतो मुखं यावत् मुखोदकमानयामि इति उक्त्वा सः ततः गच्छति। तस्मिन् समये पद्मावती चिन्तयति एषः सुसमयः, सदवकाशः इतः बहिः गन्तुम् इति। सा चिन्तयित्वा वासवदत्तां वदति, आर्ये बाष्पाकुलपटान्तरितम् आर्यपुत्रस्य मुखं यावत् निष्क्रामामः। बाष्पाकुलपटान्तरित, पटा इत्युक्ते तत्र एकविध कर्टन् अथवा स्क्रीन् तथा अस्ति। बाष्पाणि सन्ति तस्य नेत्रे, अतः इदानीं वयम् इतः गन्तुं सुलभं भवति। एतत् भासस्य अत्र तन्त्रमिति वदामः। यतः सन्निवेशस्य यत्र यद् वक्तव्यं, यस्य पात्रस्य मुखेन यद् वाक्यम् आगन्तव्यम्, एतत् सर्वं कविना पूर्वमेव सम्यक् निश्चित्य क्रियते। अतः एषः प्रसङ्गः। Each situation in this drama is so famous that not even one situation or one sentence is without propriety. औचित्यं विना किमपि नास्ति। अतः एव अस्य नाटकस्य पुनः पुनः एतदेव वदामि, नाटकस्य केवलम् उदयन वासवदत्ता कथा इति स्वीकुर्मः चेत् सामान्य प्रेमकथा एव, किन्तु अत्र रङ्गतन्त्रं वा भवतु, पदानां चयनं, वाक्यानां तत्र सन्निवेशनिर्माण कौशलं, तत्सर्वं यदा पश्यामः, very we say that this has been very well planned. Everything has been well executed without a waste of any situation or any waste of words. अतः पद्मावती तथा सूचयति। इदानीं तदा वासवदत्ता एवं भवतु इति वदति, अङ्गीकरोति। अनन्तरम् अथवा तिष्ठत्वम् इति, तिष्ठत्वम् उत्कण्ठितं भर्तारम् उञ्जित्वा अयुक्तं निर्गमनम्, अहमेव गमिष्यामि इति वदति। सा प्रथमं गन्तुम् इच्छति। अनन्तरं तत्र तस्य उदयनस्य स्थितिं यदा पश्यति तदा चिन्तयति, अहं तु मया तु गन्तव्यमेव, यतः मम मुखं सः पश्यति चेत् अनर्थं भवति। किन्तु इदानीं सः पद्मावतीं मेलितुम् अत्र आगतवान् अस्ति, अतः सा अत्रैव भवतु। अनन्तरं नवविवाहिता भर्ता अपि, एषापि पत्युः मुखं द्रष्टुम् इच्छति, अतः उत्कण्ठितं भर्तारम् उञ्जित्वा इत्युक्ते त्यक्त्वा निर्गमनम् अयुक्तम्, इतः गमनम् अयुक्तम्, एतद् उचितं न, अहमेव गमिष्यामि। सा वदति, न भवती अत्रैव भवतु, अहमेव अन्यत्र गच्छामि इति वदति। तदा चेटी तस्याः वाक्यम् अनुमोदयति। सुष्ठु आर्या भणति, एषा तु यदा यद् वक्तव्यं तदा
कदाचित् पद्मावत्याः परतया वदति, अनन्तरं कदाचित् वासवदत्तायाः परतया। इत्युक्ते सापि चतुरा। सुष्ठु आर्या भणति। आर्या इत्युक्ते पूज्या, यद् भणति यद् वदति सुष्ठु अत्यन्त योग्यं समीचीनम्। उपसर्पतु तावत् भर्तृदारिका। पद्मावती वदति इदानीं भर्तृदारिका राजपुत्री उपसर्पतु समीपं उदयनस्य समीपं गच्छतु इति वदति। पद्मावत्याः मनसि पुनः संशयः, गच्छामि वा न वा इति। किन्नु खलु प्रविशामि? सा वासवदत्तां पृच्छति। मम प्रवेशः इदानीं यतः सः खिन्नः अस्ति तत् सर्वं सर्वे याः अत्र अन्तः उपविश्य दृष्टवत्यः ताः जानन्ति। अतः इदानीं मम गमनं योग्यं वा? किन्नु खलु प्रविशामि इति पृच्छति वासवदत्ताम्। हला प्रविश। अत्र हला इत्युक्ते प्रीत्या सम्बोधयति। हला प्रविश। अत्यन्त तयोः मध्ये परस्पर मैत्री अस्ति, तेन सा वदति। इत्युक्त्वा निष्क्रान्ता सा तु ततः गच्छति। तस्मिन् समये विदूषकः गतवान् खलु जलम् आनेतुं। नलिनीपत्रेण जलं गृहीत्वा, एषा तत्र भवति पद्मावती। सः तत्र विदूषकः आगच्छति नलिनीपत्रे। तेषु दिनेषु तत्र समीपे एव सरोवरः आसीत्, प्रायः अ लेक् इन् द पैलेस् इन्नर् कोर्ट्। तत्र गत्वा तत्र कमलपुष्पाणि पत्राणि सर्वम् आसन्। सः एकस्मिन् नलिनीपत्रे जलम् आनयति। अनन्तरं सः पश्यति पद्मावतीम्। एषा तत्र भवति पद्मावती। सः वदति, ओ अत्रैव महाराणी पद्मावती, तत्र भवति पूज्या पद्मावती। तदा पद्मावती पृच्छति, यतः सा तदानीमेव तत्र प्रविष्टा इति अभिनयं करोति, as if she has entered then and there, and she doesn't know anything about all this what has happened, transpired between Vidushaka and Udayana. अतः तथा पृच्छति। आर्या वसन्तका किम् एतत्? इत्युक्ते भवतः हस्ते किम् एतदस्ति? विदूषकः वदति, एतदिदम् इदम् एतत्, दिस् इस् दट्, दट् इस् दिस् इति तस्य अर्थः। इत्युक्ते सः किं, मम हस्ते जलम् अस्ति, जलं मम हस्ते अस्ति, तावदेव इति। यतः यदा सः अपि प्रायः पद्मावतीं तस्मिन् प्रदेशे तस्मिन् क्षणे प्रायः सः प्रतीक्षां न कृतवान् आसीत्। अतः यदा एषा पृच्छति किम् एतत् इति, किमपि वक्तुं तस्याः अपि तत् क्षणं तस्याः अपि मनसि किमपि न स्फुरति। भणतु भणतु आर्यो भणतु, त्रिवारं भणतु इति वदति। तस्याः त्वरां सूचयति। अस्तु अस्तु, किम् अभवत् इति वदतु। भवती, भवती इत्युक्ते सम्बोधनं। पूज्ये, वातनीतेन काशकुसुमरेणुना अक्षिनिपतितेन साश्रुपातं खलु तत्र भवतो मुखम्, तद् गृह्णातु भवतीदं मुखोदकम्। सः अपि अत्यन्तचतुरः। सः इदानीं महाराजस्य समीपम् आगच्छति स्म। किं कृतवान्? यदा पद्मावतीं दृष्टवान्, सः कारणं तु उक्तवान्। वातनीतेन काशकुसुमपरागेण अक्षिनिपातितेन साश्रुपातं खलु तत्र भवतो मुखम्। तत्र भवतः मुखम्, उदयनस्य मुखम्, वातनीतेन काशकुसुमरेणुना। This kasha is probably it is a very big flower with lot of pollen dust. Kusuma renu, renu ityukte paragaha, the pollen of the kasha flowers that is wafted by the cool breeze and that has entered his eyes. Akshi nipatitena, akshi काव्यपठनेन समानार्थकपदानां परिचयः अपि भवति। लोचनं, नयनं, नेत्रं, चक्षु, अक्षि एवं एकस्य एव पदस्य बहु अन्य समानार्थकपदानि।
अक्षिनिपातितेन साश्रुपातं स अश्रुपातेन सहितम् इत्युक्ते दे आर् फिल्ड् वित् टीयर्स् अश्रुबाष्पाकुलम् अस्ति तस्य नेत्रम् तद् गृह्णातु भवति इदं मुखोदकम् सः किं करोति सः एतस्य एव ददाति गृह्णातु इति पद्मावतीमेव मुखोदकं गृह्णातु इति तत् कमलपत्रं तस्याः हस्ते ददाति एतद् दृष्ट्वा पद्मावती चिन्तयति अहो सदाक्षिण्यस्य जनस्य परिजनोऽपि सदाक्षिण्य एव भवति दाक्षिण्य इत्युक्ते उदारता अथवा टु मच आफ् वेरि डिप्लोमेटिक् अहो तस्याः आश्चर्यं भवति सदाक्षिण्यस्य जनस्य सदाक्षिण्यः जनः इत्युक्ते उदयनस्य विषये वदति he is such a king with so much of kindness and mercy or he understands he cannot treat anybody with any harsh words तादृशः सः यतः सा तु तस्याः वाक्यं श्रुतवती पद्मावती अपि प्रिया वासवदत्ता अपि प्रिया कथं वदामि प्रथमं वक्तुमेव तत्र कोऽपि नासीत् इति यद्यपि विदूषकः वदति तथापि वक्तुं सः बहु कष्टम् अनुभूतवान् अनन्तरम् उक्तवान् तत्रापि पद्मावत्याः गुणान् स्तुत्वा अनन्तरं वासवदत्तां पुनः स्मरामि इति एवम् उक्तवान् खलु अतः सः दाक्षिण्यवान् एव स दाक्षिण्यस्य जनस्य तादृशस्य उदयनस्य परिजनः अपि परिजनः तेन सह ये भवन्ति परिजनः इत्युक्ते सामान्यतया सेवकाः अथवा सर्वे तं परितः ये भवन्ति ते परिजनाः अतः अत्र मित्रमपि भवति परिजनः अपि स दाक्षिण्य एव भवति तस्याः मनसि आश्चर्यं तथैव सन्तोषः अपि स तु महाराजस्तु दाक्षिण्यवान् अस्ति किन्तु एषः अपि तथैव अस्ति किल सः कारणं न वदति नो चेत् यदि सः तादृशः न आसीत् तदा सः सर्वं वदति स्म वासवदत्तां स्मृत्वा महाराजः रुदितवान् एवं सर्वं किन्तु सः अपि अत्यन्त शिष्टाचारवान् यतः सः जानाति पद्मावती नवविवाहिता इदानीं कारणं यदि वदामि उदयनः किमर्थं रुदितवान् इति तदा एषा अपि दुःखम् अनुभवति तथा न करणीयम् एवं सर्वं चिन्तयित्वा सः अपि काशकुसुमरेणुकारणमेव उक्तवान् अतः अत्यन्त प्रशंसापूर्वकम् एतद् वाक्यं वदति उपेत्य समीपमागत्य जयतु आर्यपुत्रः इदं मुखोदकम् सा तत्र आगत्य वदति जयतु आर्यपुत्रः दट्स् अ यूजुवल् विशिङ्ग् द किङ्ग् इदं मुखोदकं स्वीकरोतु उदकं स्वीकरोतु इति अये पद्मावती अपवार्य वसन्तका किमिदम् अपवार्य इत्युक्ते एवं किञ्चित् हस्तम् एवम् अत्र विदूषकः अस्यां दिशायाम् अस्ति अत्र वासवदत्ता अस्ति किञ्चित् एवं हस्तम् एवं कृत्वा वसन्तका यदा अथवा कदाचित् we wink our eyes and tell something so he's just holding his hand like this what is all this vasantaka kimidam iti pruchati विदूषकः तस्य कर्णे वदति एवमिव इत्युक्ते तत्र अहं जलं स्वीकृत्य आगच्छन् आसम् तदा पद्मावतीं दृष्टवान् इति वदति तावदेव साधु वसन्तका साधु अथवा सः प्रायः एतदपि उक्तवान् काशकुसुमरेणुना भवतः नेत्रे अश्रुपातः इत्यपि प्रायः उक्तवान् अस्ति अतः एव राजा वदति साधु वसन्तका साधु इदानीं तत् जलं किञ्चित् एवं करोति आचमनम् इत्युक्ते तथा किञ्चित् एवं कृत्वा अनन्तरं प्रायः नेत्रयोः एतदपि प्रक्षालनं कृत्वा पद्मावती आस्यताम् इत्युक्ते उपविशतु इति वदति पद्मावती तस्य पार्श्वे उपविशति यद् आर्यपुत्र आज्ञापयति एतत् सर्वं सामान्य
एतद् शिष्टाचारः यदा सः यद् आदिशति तद् करोति। तदा महाराजः वदति, पद्मावती शरच्छशाङ्कगौरेण वाताविध्येन भामिनि काशपुष्पलवेनेदं साश्रुपातं मुखं मम। सः तस्यै कारणं वदति किमर्थम् एवम् अभवत् इति। शरच्छशाङ्कगौरेण वाताविध्येन भामिनि काशपुष्पलवेनेदं साश्रुपातं मुखं मम। अत्र पश्यन्तु, पूर्वं पद्मावती वासवदत्तापि एतदेव कारणम् उक्तवती। यदा तस्याः नेत्र चेटी तस्याः नेत्रे अश्रूणि पश्यति नेत्रयोः, तदा सापि वदति काशपरागेण एवम् अभवत् इति सा उक्तवती। अत्र एषः अपि एतदेव वदति काशपुष्पपरागेण इति। प्रायः भासः रामायणात् प्रेरितः। If you think of any drama or any situation, a similar situation would have happened in Ramayana, either Ramayana or Mahabharata. How Ramayana and Mahabharata, they are the source of inspiration for all. If so many versions of Ramayana are there, if somebody wants to write, even now there are people who are writing Ramayana in their own styles. Such is the beauty of Ramayana. Tatra kim bhavati, Sundarakande Hanuman Sitam yada pashyati sa vadati Ananya Raghavenaham Bhaskarena Prabhayatha iti vadati. इत्युक्ते यदि रामः भास्करः सूर्यः अस्ति, अहं तस्य प्रभा अस्मि। यथा द्वयोः अविनाभावसम्बन्धः, एकं विना अन्यः वियोगं न सहते, तादृशसम्बन्धः आवयोः इति सा वदति। पुनः युद्धकाण्डे रामः वदति, अनन्या हि मया सीता भास्करस्य प्रभायता। तत्र केवलं विभक्ति परिवर्तनेन, तत्र किं भास्करेण यथा प्रभा, अनन्या राघवेण अहम्। राघवेण अहम् अनन्या, अन्या इत्युक्ते अहं तस्य एव भागः, तद् पृथक् कर्तुं न शक्या इति। अनन्तरं सः वदति, अनन्या हि मया सीता, सीता मया अनन्या यथा भास्करस्य प्रभा। प्रभा भास्करयोः यथा विभागः अथवा पृथक्करणं, सेपरेशन्, यु केनाट् सेपरेट् द सन् एण्ड् हिस् रेस्, तथैव इति। द्वयोः मनसि समानचिन्तनम् अस्ति। तत् किमपि एषः अत्र अस्ति, सा तत्र लङ्कायाम् अस्ति, तथापि तद् किं सेम् समानहृदयसंवेदः, सेम् वेव् लेन्त्, आर् दे थिङ्क् अलैक्। तथा अत्र एषः अपि तदेव कारणं वदति। शरत् शशाङ्कगौरेण वाताविद्धेन भामिनि काशपुष्पलवेनेदं साश्रुपातं मुखं मम। भामिनी, भामिनी इत्युक्ते ओ ब्यूटिफुल् लेडी. The pollen of kasha flowers, white as the autumnal moon, tossed about by the winds, is the cause of tears that cover my face. तत्र वदति भामिनी इत्युक्ते सुन्दरी, अथवा कदाचित् अस्तु सम्बोधनमेव, किमपि प्रीत्या वदति। शरत् शशाङ्कगौरेण, शरत्काले शशाङ्कः, तद्दिने उक्तवती कथं शरत् माहिषं च शरच्चन्द्रचन्द्रिका धवलम् इति। अत्र शशाङ्कगौर, गौर इत्युक्ते धवल। शरत् शशाङ्कगौरेण, शरत्कालीन चन्द्रस्य प्रकाशवत् यदस्ति, वातविद्धेन काशपुष्पलवेन इदं साश्रुपातं मम मुखम्। कथम् अस्ति तत् सः परागः, तस्य वर्णनम् अस्ति। वाताविद्धेन, तत् वायुना अथवा
Sampreritena. The wind has blown from that direction. Kasha pushpa lavena. तद् काशपुष्पस्य परागेण लवा very very tiny dust लवेन इदम् अश्रुपातं साश्रुपातं मम मुखम् इदम् एतत् मम मुखं साश्रुपातम् इदानीम् अश्रुपातेन क्लिन्नम् आर्द्रम् कारणं सा न पृच्छति एषः एव वदति प्रिये मम नेत्रयोः काशपुष्पाणां परागः तद् यद् अत्यन्त तत् very fine dust that to talk about that. So it's as white as that Chandra's rays. So they entered my kashapushpa lavena idam sashrupatam mama mukham मम नेत्रयोः एवं नेत्रयोः बाष्पकारणम् एतदेव इति वदति अनन्तरं पुनः मनसि चिन्तयति कथमपि कारणं किमपि एतद् उक्तवान् किमर्थम् उक्तवान् इति स्वगतं स्वमनसि वदति इयं बाला नवोद्वाहा सत्यं श्रुत्वा व्यथां व्रजेत् कामं धीरस्वभावेयं स्त्रीस्वभावस्तु कातरः इयं बाला नवोद्वाहा नव उद्वाहा सत्यं श्रुत्वा व्यथां व्रजेत् उभयत्र अनुष्टुप् श्लोकः एव कामं धीरस्वभावा इयं स्त्रीस्वभावः तु कातरः सः चिन्तयति दिस् यंग गर्ल इज न्यूली वेडेड should she learn the truth she will be distressed she is no doubt a courageous little soul but a woman is by nature easily alarmed स्त्री स्वभावस्तु कातुरः स्त्रीणां विषये सः चिन्तयति इयं बाला बाला इति सा इतोपि युवतिः किञ्चित् वयसा वासवदत्तायाः अपेक्षया एषा इतोपि कनीयांसि अतः इयं बाला नवोद्वाहा इदानीं नव उद्वाहा इत्युक्ते विवाहिता नवोद्वाहा इत्युक्ते इदमिदानीम् एतस्याः विवाहः सम्पन्नः सत्यं श्रुत्वा सत्यम् इत्युक्ते किम् अहं वासवदत्तां स्मृत्वा इत्युक्ते पत्न्याः स्मरणेन अहम् अत्यन्त दुःखितः आसम् इति यदि सत्यम् अहं कथयामि तत् श्रुत्वा सा व्यथां व्रजेत् व्यथां व्रजेत् इत्युक्ते व्रजेत् इस् एक्चुअली गच्छेत् किन्तु सा दुःखम् अनुभवेत् निश्चयेन खलु यद्यपि सा अत्यन्त धीरमहिला कामं धीरस्वभावा इयम् एतावत् पर्यन्तं यत् पद्मावत्याः विषये अहं दृष्टवान् सा तु स्वभावतः धीरा एव शी इस् वेरी स्टेबल तथापि स्त्री स्वभावस्तु कातरः कातरः तत्र स्त्रीणां स्वभावे किञ्चित् कातरः किञ्चित् अधीरता तस्याः मनसि विविधभावनाः भवन्ति अतः अधीरा भवेत् इति सा वदति स्त्री स्वभावविषये एव वदति नारीणां प्रकृतिः सामान्यतया अन्यपत्न्याः विषये यदा शृण्वन्ति यद्यपि धीराः सद्गुण सम्पन्नाः तथापि तथैव न स्वीकुर्वन्ति ते अपि किञ्चित् दुःखम् अनुभवन्ति अथवा दुःखं वा कोपः वा किमपि भवति उचितं तत्र भवतो मगधराजस्य अपराह्नकाले भवन्तम् अग्रतः कृत्वा सुहृज्जनदर्शनम् इदानीं विदूषकः पुनः look at the situation and the Bhasa's technique here. If Padmavati stays there for long, सा किं पुनः पुनः एवमेव किमपि पृच्छति तदा महाराजः किं वदेत् अथवा किं कुर्यात् न जाने अतः विदूषकः इदानीम् अत्यन्त चातुर्येण
महाराजस्य कर्तव्यं स्मारयति. It is not just sitting there with Padmavati. उचितं तत्र भवतो मगधराजस्य अपराह्नकाले भवन्तम् अग्रतः कृत्वा सुहृज्जनदर्शनम्. इदानीं मगधराजः तत्र भवतो. See, अत्र भवान्, when the person is near, तत्र भवतः is he is somewhere there. तत्र भवान् is again a mark of respect. मगधराजस्य अपराह्नकाले, the आफ्टर्नून् सेशन्, तत् भवन्तम् अग्रतः कृत्वा, Udayana has approached Darshaka with some political, to do some political alliance in respect of that. So अत्र विवाहः तु सम्पन्नः, किन्तु अद्य करणीयं कार्यं बहु अस्ति. सुहृज्जनदर्शनम् इत्युक्ते probably many other युद्धस्य सिद्धता करणीया, सेनायाः सङ्घटनं, पुनः सामन्तराजानां सर्वेषां यान् मगधराजः आमन्त्रितवान् तेषां मेलनं, तयोः सह उपविश्य मन्त्रालोचनम्, एतत् सर्वं करणीयं खलु. केवलं दर्शनम् इति न, बट् ही जस्ट् मेन्शन्स् इट्. उचितं तत्र भवतु मगधराजस्य अपराह्नकाले, अपराह्न that post, it's probably this has happened during the midday. Aparanha kale bhavantam, yes, he was telling that it is very hot and all that. Some time has passed spent in this. Bhavantam agratah krutva, so you will be the special person there. Agratah krutva suhrijana darshanam. Satkaro hi nama satkarena pratishtah प्रीतिम् उत्पादयति. सत्कारः नाम, सत्कारः किं? सः यत् इदानीं साहाय्यं कर्तुम् अग्रे आगतवान् दर्शकः, अनन्तरं तद् व्याजेन स्वसाम् अथवा अनुजां पद्मावतीमपि उदयनाय पत्नीरूपेण दत्तवान् अस्ति. सः सत्कारं कृतवान् अस्ति. सः सत्कारः प्रतिष्ठः, प्रतिष्ठः इत्युक्ते स्वीकृतः, प्रीतिम् उत्पादयति इत्युक्ते कृतस्य प्रतिकर्तव्यं. यं सत्कारं सः कृतवान् अस्ति तस्य पुनः किमपि प्रत्युपकारं कृत्वा करोति चेत् प्रीतिम् उत्पादयति. It should not be one way. If whatever good deeds he has done, that has to be reciprocated. Preeti, then only it will double the affection. Tad uttishtatu tavat bhavan. So he reminds him of the of his duties. Satkara, it can be you can even say courtesy is reciprocated with courtesy. तदा राजा बाढं प्रथमः कल्पः. प्रथमः कल्पः इत्युक्ते yes, it's a primary idea अथवा it's a top priority. एषः पुनः भासनाटकेषु एव प्रतिमायामपि आसीत्. मध्यमव्यायोगे प्रथमः कल्पः इति सामान्यव्यवहारे अपि वक्तुं शक्यते. Yes, that is the first duty, first that has to be done. बाढम् इत्युक्ते अस्तु, उत्थाय गुणानां वा विशालानां सत्काराणां च नित्यशः कर्तारसुलभा लोके विज्ञातारस्तु दुर्लभाः. This can be taken as a subhashita. When in some subhashitas, how they are added to that sangraha is in Mahakavi's kavyas. It can be drama or it can be Mahakavyas. Wherever such verse comes, that can be it in generalized statements. Gunanam va vishalanam satkaranam cha nityashah kartaras sulabha loke vignatarastu durlabhaha. Loke vishalanam gunanam cha
कर्तारः नित्यशः सुलभाः. किन्तु is you can just add or tu is already there. Tu vijñātāraha durlabhaha. It is easy to find among people those that possess great virtues and constantly show courtesy. It is easy to find such people, but it is difficult to find such as appropriate these qualities. It is difficult to find such as appreciate their qualities duly. इत्युक्ते बहवः सन्ति सद्गुणशालिनः ये उपकारं कुर्वन्ति. किं तेषां संख्या तु अमिता अस्ति. किन्तु तेषां कार्यं ये स्मृत्वा तेषां विषये किमपि गौरवं समर्पयन्ति ते दुर्लभाः. पुनरेकवारं वदामि. लोके जगति विशालानां गुणानां, विशालगुण इत्युक्ते किं? महद्गुणाः, सद्गुणाः, दया, दाक्षिण्य, करुणा अथवा परोपकारः इत्यादि गुणानां कर्तारः ये अथवा ये एतादृश गुणिनः ते नित्यशः सुलभाः. बहवः सन्ति इति. एतद् अत्यन्तं विरलं न, सुलभतया द्रष्टुं शक्यते. लोके बहवः दानिनः भवन्ति, उपकारिणः भवन्ति, करुणालवः भवन्ति, अथवा धीराः. एवं सद्गुणाः ये सन्ति, गुणिनः, गुणवन्तः बहु भवन्ति. किन्तु तु विज्ञातारः दुर्लभः. तेषां यत् उत्तमकार्यम् अस्ति तद् ज्ञात्वा तस्य विषये ये गौरवं प्रकटयन्ति अथवा कृतज्ञतां समर्पयन्ति तादृशजनाः दुर्लभाः. किमर्थम् एतद् वदति इत्युक्ते, इदानीं दर्शकः मगधराजः सत्कारं कृतवान् अस्ति. सः किमपि मम विषये अत्यन्त विश्वासं दर्शितवान्. अतः मयापि किमपि तस्य यद् विश्वासः अस्ति तदनुगुणं मयापि किमपि उत्तमकार्यं करणीयम्. इदानीं पद्मावती मम पत्नी अस्ति. तस्याः इदानीं यदा राज्यप्राप्तिः एतत् सर्वं भवति तदा एव सापि सुखेन मया सह भवति खलु. अतः एतत् कृत्वा तं तोषयामि इति सः चिन्तयति. सर्वे निष्क्रान्ताः. अत्र चतुर्थः समाप्तः. अस्तु, अत्र स्थगयामः. अनन्तरं किमपि अस्ति चेत्, प्रश्नाः सन्ति चेत् पश्यामः. Vata is Vayu. Vata means that has been carried by the wind. Pushpa, when the wind blows, with a breeze, the pollen, that is how pollination also happens, isn't it? Sometimes. तद् वदति. अस्तु, प्रश्नाः न सन्ति चेत् एकं कार्यं कुर्मः. अस्मिन् अङ्के यानि पद्यानि सन्ति तत् स्वीकृत्य पुनः तद्विषये किञ्चित् पृच्छामि. तथा किञ्चित् पुनरावर्तनमपि भवति. तथा कुर्मः वा? अतः समयः अस्ति इतोपि. अस्तु, एतस्य कः वदति? Can anybody explain this verse? हस्तम् उपरि कुर्वन्ति वा? कृतवन्तः वा? नाम न दृश्यते. किम् अस्ति एतत्? कुत्सा कोऽहम् इति. ओ, तद्दिने कोऽपि उक्तवान्. अस्तु महोदय, वदतु. यु प्लीस् म्यूट् अण्ड् यु केन् एक्स्प्लेन्. किं वदाम्यहम्? न श्रूयते. अति क्षीण अस्ति ध्वनिः. ओहो, ओके. इदानीं श्रूयते. वदतु. श्रूयते वा? श्रूयते. What you want me to say? Can you explain this verse? 1 second, I will show the. I thought we will revise the shlokas. Number 6 or number 7, madam? The problem is I can't do sharing as well as this opening this. Just
Do you have the text, sir? Yes, I have. Then no problem. I will just stop sharing so that astu Dukkam vadatu. Battamulonu Ragavo. That is that the one. Dukkam Ekakshanam. Battamulonu Ragaha. Snatva Snatva. कामेनोज्जयिनीं Which one? प्रथमश्लोकः चतुर्थ अङ्के Oh, कामेनोज्जयिनीं गते मयि तदा sorry, I don't have that. मैथिली वदति वा? प्रयत्नं करोमि। अस्तु करोतु। उदयनः वदति पूर्वं यदा उज्जयिनी नगरं गतवान् तदा पद्मावतीं दृष्ट्वा सः मुग्धः वक्तुं शक्नुमः वा? मोहितः मोहितः यथा मन्मथस्य पञ्चशराः तस्य उपरि पतिताः इदानीमपि ते तादृशी एव परिस्थितिः। that is those arrows which pierced is still that is still there, the wound or whatever it is still there. इदानीं मगधराज राज्यम् आगत्य पद्मावतीं दृष्ट्वा पुनः शरः पतितः इति अनुभवामि। यदि मन्मथस्य पञ्चशराः एव सन्ति कथं षष्ठः शरः मयि पातितः। उत्तमम्, अत्युत्तमं भगिनि, धन्यवादः। राममहादेवन्, will you explain रुज्वायतं महोदय? The same padyam or the next one? Next one, रुज्वायतं, पंक्ति बलाक पंक्ति। अस्तु रुज्वायतां च विरलां च नतोन्नतां च सप्तर्षिवंश कुटिलां च निवर्तनेषु निर्मुच्यमान भुजगोदर निर्मलस्य सीमां इव अंबरतलस्य विभज्यमानाम् इति पद्यमस्ति। अन्वयः ऋज्वायता अन्वयः मास्तु, केवलं तस्य अर्थं वदतु। अर्थं ऋज्वायताम् इत्युक्ते राजा वदति सारसपङ्क्तिं दृष्ट्वा एतत् पद्यम् ऋजु आयताम् इत्युक्ते आयताम् इत्युक्ते दीर्घा, ऋजु इत्युक्ते एक समानरेखायां स्ट्रैट्। विरलाम् इत्युक्ते विच्छिन्नां च नतोन्नतां, नतः उन्नतः इति विरुद्धपदानि। sometimes bent, sometimes down and up, adha नतोन्नतां सप्तर्षि वंश कुटिलां च निवर्तनेषु, उभय भागेषु निवर्तनेषु सप्तर्षि वंश कुटिलाम् इत्युक्ते सप्तर्षि मण्डलम् अस्ति किल, तादृश वक्राम् इति अर्थः। सप्तर्षि वंश कुटिलां तथा च निर्मुच्यमान भुजगोदर निर्मलस्य, समस्तपदं निर्मुच्यमान भुजग उदर निर्मलस्य, भुजगस्य उदरः शुक्लवर्णः अस्ति। निर्मुच्यमान इत्युक्ते the snake is dropping its skin, skin rahita भुजगस्य उदरं यादृशः अस्ति तादृश निर्मल
Ambaram. The Nirmutyamana Bhujagodara Nirmalaha Ambarasya Visheshanam. Ambaratalasya Akashatalasya Seemam ityukte boundary. Rekha iti vaktum shakyate. Rekham iva vibhajyamanam. Vibhajyamanam ityukte divided. Vibhagaha kriyamanam ityarthaha. ते तत्र उपरि डयन्तः सन्ति. वदतु. So adhaha शुक्लवर्णः आकाशः विभागः कृतः सारसपङ्क्त्या इति इत्यर्थः. एतत् सारतपङ्क्तिम् इति अत्र नास्ति, पद्यं मध्ये नास्ति, परन्तु अध्याहृतः. एतत् सारसपङ्क्तिं पश्यामि. एतत् पद्यं सर्वमपि सारसपङ्क्तेः विशेषः. अन्यत् किमपि वक्तुम् इच्छति चेत् वदतु. अस्मिन् विषये निर्मुच्यमान भुजगोदर निर्मलः is a beautiful comparison. किमित्युक्ते that nirbhujyamana skin is translucent skin. Yes. Or in akashe vayam pashyamaha what they say as Milky Way. Milky Way is white like that and translucent. And that is divided by this Sarasa Pankti, which is a straight two halves of a straight line, which divides the, I think it is, what he means is the Milky Way is divided by this row of Sarasa birds. So that is very... not Milky Way. It is as if dividing the sky, or it can even be, if it is of a V shape, like an arrow. Even like a hit at the sky, like to divide the sky. Tathapi bhavet. Yes. So it's a very beautiful description of the Sarasa Pankti. But this is a very common description in many other kavyas also. The Sarasa Pankti, flying upwards, being described by kavis is a common feature in many other. I think Raghuvamsha has a similar thing in Kalidasa. He's Sri Lanka inspired by Ayodhya. Bhasa in so many ways. Not just one or two. From Bhasa's Natakas, Kalidasa has taken lot of inspiration, or it can be, as I told, sometimes great minds think alike. Even that might have happened, but that is also there. Bhasa, by the way he is inspired by Valmiki, like that. Each one is inspired by the previous. I thought of the Kalidasa's description of when Rama and Sita were flying to Ayodhya from Sri Lanka. He is looking at the Ganga Yamuna Sangamam. In that there is one padyam that actually describes, comparing it to Sarasa, white cranes and blue cranes, flying together. Uttama Mahodaya. Next. Dhanyavad. Anybody is there? Maithili uktavati kala. Girvani. Madhumadakala madhukara. Tritiya padyam vadati va bhagini? अहं प्रयत्नं करोमि. अस्तु प्रयत्नः एव. मधुमदकला मधुकरा मदनाताभिः प्रियाभिरूपगूढाः पादन्यासविषण्णा वयमिव
कान्ता वियुक्ताः स्युः। हा, एतत् श्लोके हा, भ्रमरः वक्तुं प्रसङ्गः कः? विदूषकः तान् वारयितुम् इच्छति। हा, भगिनि न प्रयत्नं करोमि, अन्य श्लोकं प्रयत्नं करोमि, क्षम्यताम्। अस्तु। मीता वदति वा? मीता? हा, आं महोदय। हा, एतस्य अर्थं वदति वा? एतस्य श्लोके हम्म, उदयनः कथयति हम्म, एतस्य तात्पर्य अस्ति माधवीलता मण्डले प्रवेश्य भ्रमराः न पीडनीयाः इति सत्यं। शॉर्ट अस्ति। किन्तु कथयति भ्रमराः पुष्परसस्य पीत्वा रसं पीत्वा, मत्ताः भवन्ति। कामासक्तिभिः स्वस्वप्रियाभिः आलिङ्गनं कुर्वन्ति। अतीव आनन्दम् अपि अनुभवन्ति। पादन्यासविषण्णा यदि इदानीं अस्माकं प्रवेशेन पादन्यास श्रुत्वा भयभीताः भविष्यन्ति। तत् समुचितं न स्यात्। अतः बहिर्भागे एव उपविशामः इति भावः अस्ति। उत्तमम्। अस्मच्चरणविन्यास च पादन्यास इत्युक्ते वयं यदा प्रविशामः तदा तेषाम् अङ्गः भवति। अतः उत्तमं भगिनि। चतुर्थश्लोकम् एतत् अहं करोमि। अस्तु, गीर्वाणी वदति वा? वदतु। आम्। पद्मावती बहुमता मम यद्यपि रूपशीलमाधुर्यैः वासवदत्ता बद्धं न तु तावन्मे मनो हरति। अस्य श्लोके उदयनः वदति तस्य मनः वासवदत्ता विषये एव अस्ति। यद्यपि पद्मावती अपि सुन्दरः अस्ति, सुन्दरी अस्ति, सुन्दरी अस्ति। यद्यपि तस्य मनः वासवदत्ता प्रति एव गमिष्यति इति वक्तुम् इच्छति। एवमेव वा महोदय? न, उभयोः मध्ये द्वे अपि प्रिये एव, किन्तु यथा वासवदत्ता मनः हरति तथा पद्मावती न हरति। वदतु भवती। न हरति इति वा? न हरति इत्युक्ते मनः पद्मावती एतत् वासवदत्ता इव न हरति, मनः न हरति इति। हरति इस् अपहरति, takes away my mind, or she has not attracted me as well, or my mind is वासवदत्ता। तथा। उत्तमं भगिनि, धन्यवादः। चतुर्थपद्यं। पञ्चमपद्यं कः वदति? अनेन परिहासेन इति अस्ति। सुलभमेव अस्ति, अन्ये प्रयत्नं कुर्वन्तु। आङ्ग्लभाषया वदन्ति चेदपि चिन्ता नास्ति। तथा चित्र। अस्तु। नमस्ते भगिनि। अस्मिन् पद्ये अनेन परिहासेन व्याक्षिप्तं मे मनस्त्वया ततो वाणी तथैवेयं पूर्वाभ्यासेन निःसृता इति। तत्र विदूषकः पद्मावत्यां प्रशंसा करोति। तदा सः राजा वदति
एवं परिहासेन सः अस्तु भवतु अहं वासवदत्ताय तव प्रशंसा वासवदत्तायां वदामि इति वदति। एतत् श्रुत्वा विदूषकः विदूषकः आम् विदूषकः एव क्षम्यताम्। सः वदति वासवदत्ता कुत्र अस्ति, सः तु पूर्वमेव दिवङ्गता मृता अस्ति इति। तदा राजा वदति अनेन परिहासेन तव परिहासशब्देन मम मनः पूर्वं वासवदत्तायां प्रति गतं, यथा सा मृता इति न अनुभवामि, इतोपि जीविता अस्ति इति अहम् अनुभवं कृतवान्। तदेव अस्य अस्मिन् पद्ये अस्ति इति अतः एवम् उक्तवान् इति। अतः उत्तमं भगिनि। अग्रिमः श्लोकः मुक्कै कृष्णमूर्ति वदति वा महोदय? दुःखं त्यक्तुं वदति वा महोदय? राम राम। दुःखं त्यक्तुं बद्धमूलो अनुरागः स्मृत्वा स्मृत्वा याति दुःखं नवत्वं यत्र त्वेषा यत् विमुच्येह बाष्पं प्राप्तान्रण्या याति बुद्धि प्रसादम्. I will tell can I tell it in English? Yes, definitely, sir. Say the deep-rooted passion is difficult to forget. By thinking again and again, I get hurt. With every remembrance, I get hurt. So, but I can clear my mind by shedding tears, and my mind might attain calm and tranquility. Very good, sir. Thank you. सर्वे अत्यंत चतुराः कोविदाः एव। अग्रिमश्लोकं अद्यतनश्लोकं केवलं श्लोकद्वयं वा त्रयम् अस्ति, तदपि समापयामः। कृपया हस्तमुन्नयन्तु नूतनाः। अदर्स् प्लीज। अस्तु, अत्र शङ्करी भगिनी वदतु। नमस्ते महोदये। नमस्ते। शरत् शशाङ्क गौरेण वाताविध्येन भामिनी पाशपुष्पलवेनेदं शाश्रुपातं मुखं मम। तेनः वदति वाताविध्ये हे भामिनी इति पद्मावतीम् आहूय पाशपुष्पलवेन वाताविद्धेन पाशपुष्पलवेन वायुना प्रसृत मकरन्दधूल्या तत् कथमस्ति इत्युक्ते शरत् शशाङ्क गौरेण शरच्चन्द्रस्य धवलवर्णः इव वर्णः तस्य तादृश परागः मम नेत्रे पतितम् इति कारणेन मम साश्रुपातम् अस्ति इति। यम् अग्रिमं वदामि वा? न, अन्यं पृच्छामः। तत्र किञ्चित् भासस्य विषये अपि वक्तुं शक्यते। दट् पराग कथं भवति एतत् शरच्चाम्प एतत् श्लोकम् अनुष्टुप् एव वा? सत्यम्, अनुष्टुप् श्लोकः। शरच्चन्द्रस्य वर्णनं अस्ति। परागस्यापि कदाचित् एतत् अत्यन्त सहजतया भवति। नो द सिचुएशन् इस् वेरि वेरि न्याचुरल् खलु। तत्र कविः कथम् अस्मिन् काले एतत् कथं भवति, एतत् अस्माभिः तथा वक्तुं न शक्यते इति। तदपि यत् भवन्तः भासकवेः चिन्तयन्ति तदपि वक्तुं शक्नुवन्ति।
अस्तु अग्रिमश्लोकं जानकी वा एतदेकं वक्तुम् इच्छामि वदतु रामसीतयोः समानभाषणम् इति महोदय उक्तमस्ति सूर्यस्य प्रभा इव इति महोदय एव पाठितम् आसीत् एवं महावीरवैभवं रघुवीरगद्ये तत्र प्रथमश्लोकः एव जयत्याश्रितसन्त्रासध्वान्तविध्वंसनोदयः प्रभावान् सीतया देव्या परमं व्योमभास्करः इति पुनः उत्तमं भगिनि रामः अपि कण्ठपाठं कृतवती वा भगिनी रघुवीरगद्यं नैव किन्तु प्रयत्नं कृतवती सुन्दरकाण्डपर्यन्तं कण्ठस्थम् अभवत् युद्धकाण्डं बहु युद्धकाण्डं तथा उत्तरकाण्डं करोतु भवती तदपि यतः पठनेन आनन्दः भवति तस्य प्रतिदिनम् अपारपारावार तत् सुन्दरकाण्डम् एकश्लोकः इति कारणेन सत्यम् एका एव चूर्णिका समग्र सुन्दरकाण्डस्य पुनः तद् शरणागति अपि द्वयोः अपि समानभाषणम् इति ज्येष्ठाः वदन्ति बहुत्र वयं द्वयोः समानभाषणं श्रोतुं शक्नुमः वाल्मीकिरामायणे इति सकृदेव प्रपन्नाय पुनः प्रणिपातप्रसन्ना हि एवं श्लोकद्वयमपि एतद् वक्तुम् इष्टवती धन्यवादः महोदय का जानकी वा आम् अस्तु वदतु जानकी राजाराम इयं बाला नवोद्वाः तत्पूर्वं भवती उक्तवती खलु पति समान चिन्तनं पति आदर्श दम्पति इति कार्यक्रमः भवति खलु दूरदर्शने तादृशं तद् आख्याति रामायणे अस्ति खलु आख्याति हृदयं हृदा इति अस्तु अत्र इयं बाला नवोद्वाः सत्यं श्रुत्वा व्यथां व्रजेत् कामं धीरस्वभावेयं स्त्रीस्वभावस्तु कातरः अनुष्टुप् छन्दसि अस्ति राजा पूर्वतन उदयन राजा उदयनः पूर्वतन श्लोके तद् कथं तस्य नेत्रयोः कारणं वदति इदानीं स्वगतं चिन्तयति अन्तः चिन्तयति यद्यपि एषा बाला तु नवोद्वाः इदानीमेव विवाहिता अस्ति सत्यं एतादृशं मम चिन्तनं श्रुत्वा किमर्थं मम नेत्रयोः अश्रु प्रपातः इति सत्यं तत् यथा तथ्यं सा शृणुयात् चेत् तस्य मनसि दुःखं भवति सा तु धीरस्वभावा एव परन्तु स्त्रीणां स्वभावः तु भीरुः स्त्री तु भीरुः इति ते भवन्ति भीरवः भवन्ति इति कारणात् अहम् एतादृशं एतत् कारणं दत्तवान् इति सः चिन्तयति इयं बाला नवोद्वा अस्तु भगिनि धन्यवादः अन्तिमः श्लोकः पूर्णिमा भगिनि नमो नमः महोदय नमो नमः उदयनः वदति गुणानां वा विशालानां सत्काराणां च नित्यशः कर्तारः सुलभा लोके विज्ञातारस्तु दुर्लभाः विज्ञातारस्तु एकपदं विज्ञातारस्तु दुर्लभाः King Udayana says men of eminent virtues are easily found in this world as those whose hospitable treatment is unfailing. But it is difficult to find men who duly appreciate these qualities. उत्तमम्
उत्तमं भगिनि। धन्यवादः महोदय। अस्तु, अद्य समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादाः। शुभरात्रिः। अग्रिम सोमवासरे 6:30 पुनर्मिलामः। शुभरात्रिः।